ॐ गणानान्त्वा गणपतिगुं हवामगे कविं कवीनामुपवश्रवस्तमं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम्। ॐ श्री महागणपतये नमः। स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। स्वाहा। ॐ नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुधाय श्रीवरदमूर्तये नमो नमः। स्वाहा। ॐ कालस्वरूपाय विद्महे काला तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्। स्वाहा। ॐ वृषभध्वजाय विद्महे किरिनिगस्ताय धीमहि गुरु प्रचोदयात्। स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं। बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभ बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभ बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभ बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं स्वाहा। देवानां च ऋषीणां च जनसन्निभ बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभ बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभ बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभ बुद्धिभूतं त्रिलोकेश तं नमामि बृहस्पतिं स्वाहा। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभ स्वाहा। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघुवे केतुवे नमः स्वाहा। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघुवे केतुवे नमः स्वाहा। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघुवे केतवे नमः स्वाहा। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघुवे केतवे नमः स्वाहा। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघवे केतवे नमः स्वाहा। आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राघवे केतवे नमः स्वाहा। आदित्याय स्वाहा। ॐ अङ्गारकाय स्वाहा। ॐ शुक्राय स्वाहा। ॐ सोमाय स्वाहा। ॐ बुधाय स्वाहा। ॐ बृहस्पतये स्वाहा। ॐ शनैश्चराय स्वाहा। ॐ राघुवे स्वाहा। ॐ केतवे स्वाहा। आदित्याधीनवग्रहदेवताभ्यो नमः स्वाहा। ॐ बृहस्पते अधियधर्यो आर्गात् द्विमद्विपाते क्रतो मर्जनेषु यद्दीदय तव सर्त प्रजात तदस्मासु द्रविणं देगि चित्र इन्द्रमरुत्व इगपागि सोमं यथाचार्याते अभिभसुतस्य तव प्रणीति तव शूरशर्मण्णा विवासन्ति कवयस्सु यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्तात् विषेमत सुरुचो वेन आवह स बुध्न्या उपमा अस्य विष्टा सदश्च योनिमसदश्च विवह अतिदेवता प्रत्यधिदेवता शगिताय ॐ नमो भगवते बृहस्पतये नमः। आय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् स्वाहा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते स्वाहा। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् स्वाहा। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् स्वाहा। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। वेदात्मकाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्मा प्रचोदयात् स्वाहा। वाग्देव्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् स्वाहा। गुरुब्रह्मा गुरुविष्णुः गुरुदेवो महेश्वरः। गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरवे सर्वलोकानां विसजे भवरोगिणां निधये सर्वविद्यानां श्री दक्षिणामूर्तये नमः। स्वाहा। वाकर्ताविव संपृक्तौ वाकर्त प्रतिबर्धये जगदपितरो वन्दे पार्वती परमेश्वरौ। स्वाहा। पूज्याय भारताय च भजतां कल्पवृक्षाय नमतां कामधेनुवे। साई रामाय विद्महे आत्मरामाय धीमहि तन्नो बाबा प्रचोदयात्। श्रुतिस्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करम्। अपार करुणा सिन्धुं ज्ञानतं शान्तरूपिणं श्रीचन्द्रशेखरं गुरुं प्रणमामि मुतान्वगं। श्रीमान् वेङ्कटनाथार्य कविदार्ककेसरी वेदाञ्चार्या च वर्यो मे सन्निधत्तान् सदाद्कृते। तत्पुरुषाय विद्महे शेषात्रिनादाय धीमहि तन्नो सद्गुरु प्रचोदयात्। दत्तात्रेयाय विद्महे दिगंबराय धीमहि तन्नो दत्त प्रचोदयात्। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। तत्पुरुषाय विद्महे वडलूर स्वामियै धीमहि तन्नो वल्ललार प्रचोदयात्। स्वाहा। आञ्जनेयाय विद्महे वायुपुत्राय धीमहि मारुति प्रचोदयात्। स्वाहा। वज्रनकाय विद्महे तीक्ष्णदंगुष्टराय धीमहि तन्नो नरसिंह प्रचोदयात्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यगं। स्वाहा। ताय धीमहि तन्नो स्कन्द प्रचोदयात्। स्वाहा। भूतनाथाय विद्महे भवनन्दाय धीमहि तन्नो धर्मशास्ता प्रचोदयात्। स्वाहा। तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात्। स्वाहा। तत्पुरुषाय विद्महे स्वर्णभक्षाय धीमहि तन्नो गरुड प्रचोदयात्। स्वाहा। कालकालाय विद्महे कालभैरवाय धीमहि तन्नो स्वर्णाकर्षण भैरव प्रचोदयात्। स्वाहा। மகாகணபதயே நமோ நமः. அடுத்து வேற ஏதாவது இருக்கா? ஆஞ்சநேயர் பிரச்சோதயாத். ஸ்வாஹா. ஓம் கலையாத கல்வியோம் குறையாத வயதுமோர் கபடு மாறாத நட்போம் கன்றாத வளமையோம் குன்றாத இளமையோம் கழுப்பினி இல்லாத உடலோம் சலியாத மனமோம் அன்பகலாத மனைவியோம் தவறாத சந்தானமோம் தாழாத கீர்த்தியோம் மாறாத வார்த்தையோம் தடைகள் வாராத கொடையோம் தொலையாத நிதியமோம் கோணாத கோளுமொரு துன்பமில்லாத வாழ்வோம் துய்யனின் பாதத்தில் அன்போம் உதவி பெரிய தொண்டரொடு கூட்டு கண்டாய் அலையாழி அறுத்துயலும் ஆயனது தங்கையே ஆதி கடவுரின் வாழ்வே அமுதீசர் ஒருபாக மகளாத சுகபாணி அருள்வாமி அபிராமியே. விஸ்வேஸ்வராய சதா சிவாய ஸ்ரீமன்மகாதேவாய நமः. त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्. विद्महे किरिनिगस्ताय धीमहि तन्नो गुरु प्रचोदयात्. ॐ देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं. स्वाहा. ॐ पूर्णाहुतिमुत्तमां जुघोति सर्वं वै पूर्णाहुतिः सर्वामेवाप्नोति अत इयं वै पूर्णाहुतिः सर्वामेव प्रतितिष्ठति. पूर्णमत पूर्णमिदं पूर्णा पूर्णमुदच्यते पूर्णमेव अवशिष्यते. स्वाहा. पूर्णाहुति समर्पयामि. அவ்வளோதான், ஓவர்.